अथ 32 सर्गः। ततः शासनमाज्ञाय भ्रातुः प्रियकरम् हितम् गत्वा सप्रविवेशाशु सुयज्ञस्य निवेशनम् तम् विप्रमज्ञगारस्थम् वन्दित्वा लक्ष्मणोऽब्रवीत् सखेभ्यागच्छ पश्य त्वम् वेश्म दुष्करकारिणः। ततः सन्ध्यामुपास्थाय गत्वा सौमित्रिणा सह वृद्धम् सप्राविशल्लक्ष्म्या रम्यम् रामनिवेशनम् तमागतम् वेदविदम् प्राञ्जलिः सीतया सह सुयज्ञमभिचक्राम राघवोऽग्निमिवार्चितम् जातरूपमयैर्मुख्यैरङ्गदैः कुण्डलैः शुभैः सहेमसूत्रैर्मणिभिः केयूरैर्वलयैरपि अन्यैश्च रत्नैर्बहुभिः काकुत्स्थः प्रत्यपूजयत् सुयज्ञम् स तदोवाच रामः सीता प्रचोदितः हारम् च हेमसूत्रम् च भार्यायै सौम्यहारय दशनाम् चाथ सा सीता दातुमिच्छति ते सखी अङ्गदानि च चित्राणि केयूराणि शुभानि च प्रयच्छति सखी तुभ्यम् भार्यायै गच्छति वरम् पर्यङ्कमग्र्यास्तरणम् नानारत्नविभूषितम् तमपीच्छति वैदेही प्रतिष्ठापयितुम् त्वयि नागः शत्रुञ्जयो नाम मातुलोऽयम् ददौ मम तम् ते निष्कसहस्रेण ददामि द्विजपुङ्गवा इत्युक्तः स तु रामेण सुयज्ञः प्रतिगृह्य तत् रामलक्ष्मणसीतानाम् प्रयुयोजाशिषः शिवाः अथ भ्रातरमव्यग्रम् प्रियम् रामः प्रियम् वदम् सौमित्रिम् तमुवाचेदम् ब्रह्मेव त्रिदशेश्वरम् अगस्त्यम् कौशिकम् चैव तावुभौ ब्राह्मणोत्तमौ अर्चयाहूय सौमित्रे रत्नैः सस्यमिवाम्बुभिः तर्पयस्व महाबाहो गोसहस्रेण राघव सुवर्णरजतैश्चैव मणिभिश्च महाधनैः कौसल्याम् च य आशीर्भिर्भक्तः पर्युपतिष्ठति आचार्यस्तैत्तिरीयाणामभिरूपश्च वेदवित् तस्य यानम् च दासीश्च सौमित्रे सम्प्रदापय कौशेयानि च वस्त्राणि यावत् तुष्यति सद्विजः सूतश्चित्ररथश्चार्यः सचिवः सुचिरोषितः तोषयैनम् महार्हैश्च रत्नैर्वस्त्रैर्धनैस्तथा पशुकाभिश्च सर्वाभिर्गवाम् दशशतेन च ये चैमे कठकालापा बहवो दण्डमाणवाः नित्यस्वाध्यायशीलत्वान्नान्यत् कुर्वन्ति किञ्चन अलसास्वादुकामाश्च महताम् चापि सम्मताः तेषामशीतयानानि रत्नपूर्णानि दापय शालिवाहसहस्रम् च द्वेषते भद्रकांस्तथा व्यञ्जनार्थम् च सौमित्रे गोसहस्रमुपाकुरु मेखलीनाम् महासङ्घः कौसल्याम् समुपस्थितः तेषाम् सहस्रम् सौमित्रे प्रत्येकम् सम्प्रदापय अम्बा यथा नो नन्देच्च कौसल्या मम दक्षिणा तथा द्विजातीम् स्तान् सर्वान् लक्ष्मणार्चय सर्वशः ततः पुरुषशार्दूलस्तद्धनम् लक्ष्मणः स्वयम् यथोक्तम् ब्राह्मणेन्द्राणामददाद्धनदो यथा अथाब्रवीद्बाष्पगलाम् तिष्ठतश्चोपजीविनः सप्रदाय बहुद्रव्यमेकैकस्योपजीवनम् लक्ष्मणस्य च यद्वेश्म गृहम् च यदिदम् मम अशून्यम् कार्यमेकैकम् यावदागमनम् मम इत्युक्त्वा दुःखितम् सर्वम् जनम् तमुपजीविनम् उवाचेदम् धनाध्यक्षम् धनमानीयताम् मम ततोऽस्य धनमाजह्नुः सर्व एवोपजीविनः सराशिः सुमहांस्तत्र दर्शनीयो ह्यदृश्यत ततः स पुरुषव्याघ्रस्तद्धनम् सह लक्ष्मणः द्विजेभ्यो बालवृद्धेभ्यः कृपणेभ्यो ह्यदापयत् तत्रासीत् पिङ्गलो गार्ग्यस्त्रिजचो नाम वै द्विजः क्षतवृत्तिर्वने नित्यम् फालकुद्दाललाङ्गली तम् वृद्धम् तरुणी भार्या बालानादाय दारकान् अब्रवीद्ब्राह्मणम् वाक्यम् स्त्रीणाम् भर्ता हि देवता अपास्य फालम् कुद्दालम् कुरुष्व वचनम् मम रामम् दर्शय धर्मज्ञम् यदि किञ्चिदवाप्स्यसि स भार्याया वचः श्रुत्वा शाटीमाच्छाद्य दुःच्छदाम्
सप्रातिष्ठत पन्थानम् यत्र रामनिवेशनम् भृग्वङ्गिरः समन्दीप्त्या त्रिजटम् जनसंसदि आपञ्चमायाः कक्ष्यायानैतम् कश्चिदवारयत् स राममासाद्य तथा त्रिजटो वाक्यमब्रवीत् निर्धनो बहुपुत्रोऽस्मि राजपुत्रमहाबला क्षतवृत्तिर्वने नित्यम् प्रत्यवेक्षस्व मामिति तमुवाच ततो रामः परिहाससमन्वितम् गवाम् सहस्रमप्येकम् न च विश्राणितम् मया परिक्षिपसि दण्डेन यावत्तावदवाप्स्यसे सशाटीम् परितः कट्याम् सम्भ्रान्तः परिवेष्ट्यताम् आविध्यदण्डम् चिक्षेप सर्वप्राणेन वेगतः सतीर्त्वा सरयूपारम् दण्डस्तस्य कराच्युतः गोव्रजे बहुसाहस्रे पपातो क्षणसन्निधौ तम् परिष्वज्य धर्मात्मा आतस्मात् सरयूतटात् आनयामास तागावस्त्रिजटस्याश्रमम् प्रति उवाच च तदा रामस्तङ्गार्ग्यमभिसान्त्वयन् मन्युर्न खलु कर्तव्यः परिहासो ह्ययम् मम इदम् हि तेजस्तव यद्दुरत्ययम् तदेव जिज्ञासितुमिच्छता मया इमम् भवानर्थमभिप्रचोदितो वृणीष्व किम् चेदपरम् व्यवस्यसि ब्रवीमि सत्येन न ते स्म यन्त्रणाम् धनम् हि यद्यन्मम विप्रकारणात् भवत्सु सम्यक् प्रतिपादनेन मयार्जितम् चैव यशस्करम् भवेत् ततः स भार्यस्त्रिजटो महामुनिर्गवामनीकम् प्रतिगृह्य मोदितः यशोबलप्रीतिसुखोपबृंहिणीस्तदाशिषः प्रत्यवदन्महात्मनः स चापि रामः प्रतिपूर्णपौरुषो महाधनम् धर्मबलैरुपार्जितम् नियोजयामास सुहृज्जने चिराद्यथार्हसम्मानवचः प्रचोदितः द्विजः सुहृद्भृत्य जनोऽथवा तदा दरिद्रभिक्षाचरणश्च यो भवेत् न तत्र कश्चिन्न बभूव तर्पितो यथार्हसम्माननदानसम्भ्रमैः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 32 सर्गः।